स्मरामि ललितावदनारविन्दं बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीं रत्नाङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रीक्षचापकुसुमेषु सुलेढनानां प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायकपूजनीयं पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यं प्रातस्तु वे परशिवां ललितां भवानीं त्रय्यन्तवेज्य विभवां करुणानवत्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूरां प्रातर्वदामि ललिता तव पुण्यनामा कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्दवतेति वचसां त्रिपुरेश्वरीति यश्लोकपञ्चकमिदं ललिताम्बिकाय सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटितप्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्।